घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकेन स्नापयामि मधुस्नानं दुप्पाता अरेतायते मधुक्षरन्ति जिन्दावा माध्वीर्ना सन्त्वोखधे मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धोदकेन स्नापयामि शर्करा स्नानम् अपाग्गोरसमुद्भय सग्गो सूर्ये सन्तग्गो समाहितम् अपाग्गोरसस्यजोरसस्तम्भ गृह्णामित्तममुपयामगृहीतो सेन्द्रायत्वा जुष्टं गृह्णाम्येकते जोनिरिन्द्रायत्वा जुष्टतमम् शर्करा स्नानं समर्पयामि शर्करा स्नानान्ते शुद्धोदकेन स्नापयामि पंचामृत स्नानं पंचानदिया सरस्वती पंचामृतेन स्नापयामि पंचामृत स्नानान्ते शुद्धोदकेन स्नापयामि पुष्पोदक स्नानम् ओखदी प्रतिमोदतुभम् उक्ववती प्रजोवरी असवा इव सजित्वरिर्भिरुदा पारश्णुवा पुष्पोदकेन स्नापयामि पुष्पोदक स्नानान्ते शुद्धोदक स्नानं समर्पयामि महागणाधिपतये नमः अथ तीर्थोदक स्नानं जे तीर्थानि प्रचरन्ते श्रेकास्तानि गङ्गिणा एकाग्गुसहस्रयोजने वदन्वामि तन्मसि तीर्थोदकेन स्नापयामि महागणाधिपतये नमः अब अथमाभिषेक स्नानं करिष्ये ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः तञ्चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तमवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं त्वं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गणादीन् पूर्वमुच्चार्य वर्णादीं सदनम् अनुस्वार परतरः अर्थेन्दुलसितं तारेण रुद्धम् एतत्तव मनुष्यरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपं नादस्सन्धानं संहिता सन्धिः शैषा गणेश विद्या गणकरिषे निचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारिणं रथं च वरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तं लम्बोदरं सुप्रकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषः एवं ध्यायते नोत्यं स योगे योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते कराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः महागणाधिपतये नमः महाभिषेक स्नानं समर्पयामि अथ शुद्धोदक स्नानम् ओम
श्वेताः श्वेताक्षो रोणस्तेर्द्राय पशुपतये कारणः जामा अवलिप्ता रौद्र बाल्टी रहने दो, बाल्टी रहने देना। वो आओ, जोहर आओ, आओ। तुम लोग उठा के दे दो ना, उठा के दे दो, तुम लोग उठा के दे दो।